जय श्री कृष्ण दोस्तों, गोपाल सहस्त्र नामावली। ओम देव कामदेवः कामभिश्रोमणिः श्री गोपालः महीपालः सर्ववेदान् पारगः धरणीपालकः धन्यः पुण्डरीकः सनातनः गोपतः भूपतः शास्ता प्रहर्ता विशतो मुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवः जगद्दाता जगद्भर्ता जगद्वसु मत्स्यः भीमः कुहुभर्ता हर्ता बारामूर्तिमान् नारायणः ऋषिकेश गोविन्दः गरुडध्वजः गोकुलेन्द्रः महाचन्द्रः शबरीप्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभाः दुर्वासाः कपिलः भौमः गोविन्दः गोपतिगोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्र गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधः कलङ्करहितः चन्द्रः बिम्बास्यः बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामः नीलाम्बरः देवः हलिदुर्मदभर्दन सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिवः शिवतमः भेत्ता बलारातिप्रपूजकः कुमारीवरदायी वरेण्यः मीनकेतनः नरः नारायणः धीरः राधापतिः उदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रीतिराजः वृन्दापतिः कुलं ग्रामी धामी ब्रह्म सनातनः रेवतीरमणः रामः चञ्चल चारुलोचनः रामायण शरीरो अयं रामः रामः श्रियपतिः सर्वरः सर्वरी सर्वः सर्वत्र सुखदायकः राधा राधियता राधी राधाचित्तप्रमोदकः राधारतिसुखोपेतः राधामोहनतत्परः राधावशीकरः राधाहृदयाम्भोजषट्पदः राधालिङ्गनसमोहः राधानर्तनकौतुकः राधासञ्जातसम्प्रीतः राधाकामफलप्रदः वृन्दापतिः कोकनिधिः कोकशोकविनाशकः चन्द्रापतिः चन्द्रापतिः कोदण्डभञ्जनः रामो दाशरथिः रामभृगवंशसमुद्भवः आत्मा रामः जितक्रोधः मोहः मोहान्धभञ्जनः वृषभानुः भवः भावः काश्यपीय करुणानिधिः कोलाहलः हली हाली हली हलधरप्रियः राधामुखाब्जमार्तण्डः भास्करः रविजः विदुः विधि विधाता वरुण वारुण वारुणी प्रिय रोहिणी हृदयानन्दः वसुदेवात्मजः बली नीलाम्बरः रोहिणे जरासन्धवधः अमलः नागः नवाम्बः वृद्धः वीरः वरदो बली गोपथः विजयी विद्वान् क्षिपविष्टः सनातनः परशुराम वचोग्राही वरग्राही शृगालः दमघोषोपदेष्टा रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधिविघातः द्वारकावासतत्त्वगः हुताशनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरः प्रभुः विभुशरासनः धन्वी गणेशः गणनायकः लक्ष्मणः लक्षणः लक्ष्यः रक्षोवंशविनाशनः वामनः वामनीभूतः अवामनः वामनारूहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानी दाम बदाहुई शमी भक्तानुकारी भगवान। केशवः अचलधारकः केशा मलुहा मोही वृषासुरविघातकः अघासुरविनाशी पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंसमृत्युः महामखी अश्वमेधः वाजपेयः गोमेध नरमेधवानः कन्दर्पकोटिलावण्यः चन्द्रकोटिसुशीतलः रविकोटिप्रतीकाशः वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता कमलवाञ्छितप्रदः कमली कमलाक्षः कमलामुखलोलुपः कमलाव्रतधारी कमलाभः पुरन्दरः सौभाग्यदखचितः महामायी मदोत्कटः तारकार्यः सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियः दान्तः रामः राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरः रामः वीरः वारिधिवन्दनः खरदूषणसंहारी साकेतपुरवासिनः चन्द्रावलीपतेः कुलः केशी कंसवधः अमरः माधवः मधुआ माधवी माधविकः माधवः मधुः मुञ्जाटवीगाहमानः धनुष्कारी धरात्मजः वंशीवटविहारी गोवर्धनवनाश्रयः तालवनोद्देशी भाण्डीरवनशङ्खः तृणावर्तकथाकारी वृषभानुसुतापतिः राधाप्राणसमो राधावन्दनाब्जमद्वृतः गोपो रञ्जनदेवज्ञः लीलाकमलपूजितः क्रीडाकमलसन्दोहः गोपिकाप्रीतिरञ्जनः रजकः रजनः रङ्गो रगी रङ्गमहीरुहः कामः कामरिभक्तः पुराणपुरुषः कविः नारदः देवलः भौमः बालः बालमुखाम्बुजः अम्बुज ब्रह्मसाक्षी योगी दत्तवरः मुनिः ऋषभः पर्वतः ग्रामः नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठः ब्रह्मा अहिभूषितरुद्रः गणानां त्राणकर्ता गणेशः ग्रहेलः ग्रही गणाश्रयः गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रः द्वारकेन्द्रः मथुरावल्लभः धुरी भ्रमरः कुन्तली कुन्तीसुतरक्षी महामखी यमुनावरदाता काश्यपस्य वरप्रदः शङ्खचूडबोद्धामः गोपीरक्षणतत्परः पाञ्चजन्यकरः रामः त्रिरामः वनजः जयः फाल्गुनः फाल्गुनसखः विराधवधकारकः रुक्मिणीप्राणनाथः सत्यभामाप्रियङ्करः कल्पवृक्षः महावृक्षः दानवृक्षः महाफलः अङ्कुशः भूसुरः भामो भामकः भ्रामकः हरिः सरलः शाश्वतवीरः यदुवंशी शिवात्मकः प्रद्युम्न बलकर्ता प्रहर्ता दैत्यः प्रभु महाधनः महावीरः वनमालाविभूषणः तुलसीदामशोभाढ्यः जालन्धरविनाशनः शूरः सूर्यः मृत्तण्डः भास्करः विश्वपूजितः रविस्तमोहावहिश्च वाण्डवः वडवानलः दैत्यदर्पविनाशी गरुणः गरुणा ग्रजः गोपीनाथः महानाथः वृन्दानाथः अवरोधकः प्रपञ्ची पञ्चरूपः लतागुल्मश्च गोपतिः गङ्गा यमुनारूपः गोदा वेत्रवती कावेरी नर्मदा तापी गण्डकी सरयू सर्वाङ्गी सर्वलोचनः सुधामयः अमृतमयः योगिनी वल्लभः शिवः बुद्धः बुद्धमतां श्रेष्ठः विष्णुः जिष्णुः शचीपतिः वंशधरः लोकः विलोकः मोहनाशनः रवरावः रवः रावः बालः बालबलाहकः शिवः रुद्रः नलः नीलः लाङ्गलाश्रयः पारदः पावनः। हंसः हंसारूढः जगत्पतिः मोहिनी मोहन माया महामायी महामखी वृषः वृषाकपिः कालः काली दमनकारकः कुब्जाभागप्रदः वीरः रजकक्षयकारकः कोमलः वारुणः राजा जलजः जलधारकः कः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमण सुन्दरः द्वादशारण्यसम्भोगी स्फुरणालः कामः श्यामः सुखः श्रीदः श्रीपतिः श्रीनिधः कृतः हरिः हरः नरः नारः नरोत्तमः इषुप्रियः गोपालीचित्तहर्ता कर्ता संसारतारकः आदिदेवः महादेवः गौरी गुरुः अनाश्रयः साधुः माधुः विदुः धाता त्राता अक्रूरप्राणः रोलम्बीय हयग्रीवीय वानरार्यः वनाश्रयः वनी वनाध्यक्षः महावैद्यः महामुनिः स्यमन्तकमणिप्राज्ञः विज्ञः विघ्नविघातकः गोवर्धनः वर्धनीयः वर्धिनीवर्धनः प्रियः वर्धन्यः वर्धनः वर्धि वार्धिन्यः सुमुखप्रियः वर्धितः वृद्धकः वृद्धः वृन्दारकजनप्रियः गोपालरमणीभर्ता सामुकुष्ठविनाशनः रुक्मिणीहरणप्रेमः प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता नरः नारायणः बली गणो गणपतिः दत्तात्रेयः महामुनिः व्यासः नारायणः दिव्यः भव्यः भावुकधारकः स्वः श्रेयशमः शिवं भद्रं भावुकं भविकं शुभं शुभात्मकः शुभः शास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवः दीनानामुद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णकामी सदा कृष्णः समस्तप्रियकारकः नन्दः नन्दी महानन्दी मादः मादनकः किली मिली हिली गिली गोली गोलः गोलालः अंगली गुगली मार्की शाखी वटः पिप्पलकः कीर्ति मिलेच्छाः कालहर्ता यशोदा यशः अच्युतः केशवः विष्णुः हरिः सत्यः जनार्दनः हंसः नारायणः नीलः लीनः भक्तपरायणः जानकीवल्लभः रामो विरामः विघ्नविनाशनः शस्त्रांशुः महाभानुः वीरबाहुः महोदधिः समुद्रः अब्धेः अकूपारः पारावारः सरित्पतिः गोकुलानन्दकारौ प्रतिज्ञापरिपालकः सदा रामः कृपारामः महारामः धनुर्धरः पर्वतः पर्वताकारः गयोगेयः द्विजप्रियः कमलास्वतरः रामः रामायणप्रवर्तकः द्वौ दिव्यः दिवसः दिव्यः भव्यः भावी भयापहः पार्वती भाग्यसहितः भ्राता लक्ष्मी विलासी साहसी सर्वी गर्भी गर्वितलोचनः मुरारी लोकधर्मज्ञः जीवनः जीवनात्कः यमः यमरि यमन यामी याम विधायकः वंशुली पांशुली पांशुः पाण्डु अर्जुन बल्लभः ललिता चंद्रकामाली माली मालाम्बुजश्रः अम्बुजाक्षः महायक्षः दक्षः चिन्तामणिः प्रभुः मणिदिनमणिः केदारः बद्रीश्रः बद्रीवनसम्प्रीतः व्यासः। हे शरदपति हे कमलापति, भूलूं नहीं मैं नाम तुम्हारा, गोविंद दामोदर माधवेति, श्री कृष्ण गोविंद हरे मुरारी, हे नाथ नारायण वासुदेवा, भूलूं नहीं मैं नाम तुम्हारा, गोविंद दामोदर माधवेति। राधे राधे दोस्तों, हैप्पी जन्माष्टमी। प्लीज़ सब्सक्राइब करें चैनल को और लाइक करें, वीडियो को शेयर करें।